शुक्रस्तोत्रम् इदं शुभम् रहस्यं सर्वभूतानां शुक्रप्रीतिकरं परम् येषां संकीर्तने नित्यं सर्वान् कामान् अवाप्नुयात् तानि शुक्रस्य नामानि कथयामि शुभानि च वर्षकृद्वर्ष विघ्नकृत् ज्ञानोदयश्च तेजस्वी योगी योगविदाम्बरः दैत्य सञ्जीवन शुक्लो दैत्यनेतोष राकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोक पूजितः शुक्लमाल्याम्बरधरः श्रीचन्दन समप्रभः अक्षमालाधर काव्य तमो मूर्तिर्धर प्रदः शतमष्टोत्तरं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः य इदं पठति स्तोत्रं भार्गवस्य महात्मनः दिशमस्तोऽपि भगवान् तुष्टा स्यान्नात्र संशयः ृगोरिदम् अनन्तम् गुणप्रदम् यो भक्त्या पटे समनुजो नियतः शुचि सन् प्राप्नोति नित्यमतुलाम् श्रियमीप्सितार्थाम् राज्यम् समस्तधनधान्ययुतम् समृद्धम् ओ